आरम्भं करोतु। वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। धन्यवादः महोदय। धन्यवादः। अस्तु, गतकक्षायां वयं रघुवंशस्य पञ्चविंशतितमश्लोकं दृष्टवन्तः। षड्विंशतितमः श्लोकः। षड्विंशतितम, क्षम्यताम्। तत्र नन्दिनी एकां गुहां प्रविशति। तस्य तस्याः गुहायाः विवरणमस्ति, अतिसुन्दरम्। अद्य अग्रे किं भवति इति भविष्यति इति पश्यामः। तस्मात् पूर्वं नै प्रभृति समासे एकः अन्तिमः प्रभेदः अवशिष्यते, गति समासः इति। सङ्गणकं दृश्यते वा? आं महोदय। आ, आ, यथा अस्माभिः दृष्टं, समासस्य चतुर्धा प्रभेदाः सन्ति। आ, समासः चतुर्धः। अव्ययीभावः, तत्पुरुषः, बहुव्रीहिः, द्वन्द्वः। पुनः तत्पुरुषे चतुर्धाः, तत्पुरुषः चतुर्धाः। सामान्यः, कर्मधारयः, द्विगुः, नैप्रभृतयः। वयं सामान्यतत्पुरुष, कर्मधारयः, द्विगुः इति कृतवन्तः। नैप्रभृतयस्य चत्वारि प्रभेदाः सन्ति, पञ्चप्रभेदाः सन्ति, क्षम्यताम्। नै तत्पुरुषः, कुसमासः, गतिसमासः, प्रादिसमासः, उपपदसमासः। वयं केवलं गतिसमासस्य पठनं करणीयं। नै कु प्रादि उपपद इतः पूर्वमेव कृतवन्तः। नै समासे नै सुबन्तेन सह समस्यते, न धर्मः अधर्मः। कुसमासे कु इति सुबन्तेन समस्यते, कुपुरुषः कुत्सितः पुरुषः, कुबुद्धिः कुत्सिता बुद्धिः इत्यादि। प्रादिसमासे तु प्रादयः सुबन्तेन सह समस्यते। प्रादयः इत्युक्ते उपसर्गः। उपसर्गः। सत्यं। यथा अभिगतः, क्षम्यताम्, अभिमुखः, अभिगतः मुखं, प्राचार्यः, प्रगतः आचार्य। अत्र प्रगतः अभिगतः एतत् सर्वं प्रादि, पूर्वपदं प्रादि, प्रादयः। तदनन्तरम् उपपदसमासस्य विषये किञ्चित् ज्ञानं प्राप्तवन्तः। उपपदं नाम काचित् संज्ञा अस्ति संस्कृते व्याकरणे। उदाहरणानि: कुम्भकारः, कुम्भं करोति इति कुम्भकारः। भयङ्करः, भयं करोति इति भयङ्कारः, भयङ्करः इत्यादि। अन्तिमः प्रभेदः अस्ति गतिसमासः। रुक्मिणी महोदय, पठतु कृपया। गतिसंज्ञायुक्तं शब्दान्तरेण नित्यं समस्यते। गतिसमासः हम्म, गतिसंज्ञायुक्तं शब्दान्तरेण नित्यं समस्यते। हम्म, गतिर्नाम काचन संज्ञा। अस्य अपि हाँ, अश्वपदविग्रहः। हाँ,
यथा अस्माभिः दृष्टं कुम्भकारः कुम्भं करोति इति यत्र पूर्वपदम् अस्ति उत्तरपदम् अस्ति समस्तपदे, परन्तु विग्रहे किमपि अन्यं पदं नूतनं पदम् आगच्छति पदस्य अर्थं बोधयितुं। करोति इति अत्र अस्ति। प्रादिसमासे अपि प्राचार्यः प्रगतः आचार्यः। पूर्वपदं प्र अस्ति, उत्तरपदम् आचार्य अस्ति, परन्तु प्राचार्यः इत्यस्य अर्थः कः इति बोधयितुं गतः इति नूतनं पदम् आगच्छति। एवमेव अभिमुखः, अत्रापि अभि इति पूर्वपदं, मुख इति उत्तरपदं, गतः इति किमपि नूतनपदम् आगच्छति। केवलं गतः इति एव आगच्छेयुः इति न, किमपि अर्थं बोधयितुं किमपि नूतनपदम् आगच्छति, तत् समस्तपदे न दृश्यते। यत्र विग्रहवाक्ये समस्तपद युक्तपदानि विहाय किमपि नूतनपदम् अस्ति, तस्य अस्वपदविग्रहः इति उच्यते। अत्रापि गतिसमासे अपि नूतनपदं किमपि योजयित्वा समस्तपदस्य अर्थम् अस्ति। अतः अस्वपदविग्रहः, विग्रहवाक्ये किमपि अन्यं पदम् अस्ति। गति इत्युक्ते व्याकरणे काचित् संज्ञा अस्ति। गतियुक्तपदं किम् इति बोधयितुं बहूनि सूत्राणि सन्ति। कुत्रापि मया बहुधा दृष्टं, कुत्रापि एतत् गति गत्यर्थकधातुः नो चेत् गतिसंज्ञा एवमस्ति इति कुत्रापि न स्पष्टतया न दीयते। केवलं गतिसूचनार्थकं सूत्राणि बहूनि सन्ति इत्येव उच्यते। अतः उदाहरणानि दृष्ट्वा किञ्चित् न्यूनं अस्य समासस्य ज्ञानमेव प्राप्तुं शक्नुमः। यथा यदि वयं सूत्राधारेण पठिष्यामः, दीर्घतया ज्ञानं प्राप्तुं शक्नुमः। समासः इत्यस्मिन् पुस्तके न दीयते। व्योमा संस्थायाः सौम्या भगिन्याया अपि किमपि दीर्घतया न उच्यते तया। केवलम् एवमेव अस्ति। गति सुबन्तः गतिसमासस्य नियमः इति अस्ति। अतः उदाहरणानि दृष्ट्वा वयं किञ्चित् ज्ञानं प्राप्नुमः। उदाहरणं पठतु महोदय। अशुक्लं शुक्लं कृत्वा शुक्लीकृत्य अत्र अशुक्लं शुक्लं कृत्वा अशुक्लं किमपि अशुक्लम् अस्ति वस्तु, तस्य शुक्लं कृत्वा तदनन्तरं क्षम्यताम्, अशुक्लं वस्तु अस्ति, तस्य शुक्लम् अभवत्, शुक्लीकृत्य इति समस्तपदम्। अत्र पश्यतु, शुक्ली इति पूर्वपदं, कृत्य इति उत्तरपदम्, अशुक्लम् इति विग्रहवाक्ये किमपि नूतनपदम् अस्ति। अतः एषः अस्वपदविग्रहः। स्वपद इत्युक्ते यानि पदानि समस्तपदे सन्ति तानि एव विग्रहवाक्ये दृश्यन्ते। परन्तु अत्र किमपि अशुक्लम् इति समस्तपदे नास्ति।
तथापि विग्रहवाक्ये दृश्यते अर्थस्य अवगमनार्थम् अतः अस्वपदविग्रहः। एकं पश्यन्तु। आम्, विग्रहवाक्ये द्वान्तमस्ति। समस्तपदे ल्यप् अस्ति। गतिसमासे अपि बहूनि बहवः प्रभेदाः सन्ति। बहवः नियमाः सन्ति। परन्तु अस्मिन् वर्गे केवलं एतादृश उदाहरणानि एव वयं पश्यामः। कोविदपुस्तके तु एकमेव उदाहरणमस्ति। एतदेव एकम् उदाहरणम् अस्ति गतिसमासे। तत्र विवरणमपि नास्ति। एतत् सर्वं समासः इत्यस्मात् पुस्तकात् तदनन्तरं कोविद इति व्योमसंस्थायाः पाठात् मया स्वीकृतमस्ति। अस्तु, अग्रे। अस्वच्छं स्वच्छं कृत्वा स्वच्छीकृत्य। स्वच्छी अत्र दीर्घं भवेत्। Oh yeah, that's different. Okay. स्वच्छीकृत्य। तृतीयं भस्म कृत्वा भस्मीकृत्य। अत्र अपि पश्यन्तु। समस्तपदे अन्ते किम् अस्ति? ल्यबन्तमस्ति। विग्रहवाक्ये त्वान्तमस्ति। एतत् पदं कीदृशं पदम्? They're opposites. I mean, शुक्लम् तदस्ति। अशुक्लम्। साधुः। तदनन्तरं विभक्तिः। कः विभक्तिः? का विभक्तिः? द्वितीया विभक्ति। उत्तमं। द्वितीया विभक्तिः अस्ति। एतत् ज्ञातव्यम्। पदद्वयमपि द्वितीया विभक्तौ विभक्त्याम् अस्ति। विग्रहवाक्ये द्वान्तमस्ति। समस्तपदे ल्यबन्तम् अस्ति। एवं ज्ञातव्यं चेत् दट्स् इनफ्। अस्मिन् वर्गे एतदेव अस्ति। अस्तु, अभ्यासं कुर्मः। प्रयत्नं करोतु। रोहिणी महोदय, प्रयत्नं करोतु। नमस्ते महोदय। नमस्ते। सरलीकृत्य। So it is असरलं महोदय। असरलं सरलं कृत्वा। उत्तमम्। असरलं सरलं कृत्वा। द्वितीया विभक्ति त्वान्तं। समस्तपदे ल्यबन्तं। यथा रुक्मिणी महोदयया उक्तम्, अर्थे आपोजिट् सन्ति। उत्तमं। राजश्री महोदय। स्पष्टीकृत्य अस्पष्टं स्पष्टं कृत्वा। महोदय शृणोति वा? पुनः। अस्पष्टं स्पष्टं कृत्वा। अस्पष्टं स्पष्टं कृत्वा। सत्यम्। अर्थं जानाति किल? स्पष्टम् इत्युक्ते सम्यक् अर्थस्य विवरणं। सत्यं। कस्यापि अर्थं सम्यक् नास्ति, तस्य सम्यक् कृत्वा स्पष्टम् अस्पष्टं स्पष्टं कृत्वा स्पष्टीकृत्य
सरलीकृत्य असरलं कठिनमस्ति किञ्चित् किमपि तस्य सरलं कृत्वा सरलीकृत्य प्रशान्त महोदय हा, महोदय हा। अस्पष्टम् इति पदम् इस् नै तत्पुरुष उत्तमम् उत्तमं तस्य विग्रहं किम् न न स्पष्टं नो चेत् न इति स्पष्टः तम् तं इति उत्तमम् हर्षमहोदय उष्णीकृत्य अन् उष्णम् अनुष्णम् उष्णं कृत्वा उत्तमम् अर्थः कः किमपि उष्णं नास्ति तद् उष्णं कृत्वा चायमस्ति तस्य उष्णं नास्ति तस्य उष्णं कृत्वा प्रशान्त महोदय श्रेणीकृत्य अश्रेणं श्रेणी एव श्रेणीकृत्य श्रेणीम् श्रेणीं कृत्वा उत्तमम् श्रेणीं कृत्वा रुक्मिणी महोदय एकक्षणं क्षम्यताम् अत्र समस्तपदे दीर्घमस्ति श्रेणी अस्ति परन्तु विग्रहे ह्रस्वमस्ति श्रेणीम् एवं वदतु मृद् कृत्य मृद् न मृदु मृदु कृत्य दीर्घम् मृदु कृत्य अमृदुः द्वितीया विभक्ति मृदु किल मृदु अस्तु अस्तु द्वितीया विभक्ति अमृदुः मृदु यथा गुरु मृदु मृदुं कृत्वा मृदु कृत्य ओके मृदुं कृत्वा अत्रापि पश्यन्तु मृदु अत्र ह्रस्वमस्ति समस्तपदे मृदु दीर्घमस्ति मृदु इति पदं पुल्लिङ्गः वा प्रायः नपुंसकमिति अहं चिन्तयामि पुल्लिङ्गे अपि स्यात् त्रिषु लिङ्गेषु अस्ति विशेषणं रोहिणी महोदय स्वादुकृत्य अस्वादुं कृत्वा उत्तमम् स्वादुं कृत्वा ह्रस्व समस्तपदे दीर्घ तावदेव अत्र केवलं चत्वारि उदाहरणानि एव सन्ति अत्र त्रीणि नव उदाहरणानि एव सन्ति समासः इत्यस्मिन् पुस्तके अन्यरीत्या अपि उदाहरणानि सन्ति सो हियर् एव्रिथिङ्ग् इस् कृत्वा there we'll see bhutva and all of that gatva etc but there the samastapada form is not directly like lyap. It takes a different form and even the vigraha is also a little difficult to understand. So this one opposite meaning
Ditya Vibhakti. But whereas for other things that are in the book, they are a little more complicated and they don't have any explanation. परीक्षार्थं तु एतत् अलम् अहं जानामि वयं परीक्षार्थमेव न पठामः परन्तु कुत्रापि सम्यक् रूपेण विवरणं नास्ति यदि पश्यामः चेत् अनन्तरं वक्ष्यामि अस्तु प्रश्नाः सन्देहाः सन्ति वा अस्तु अग्रे सरामः रघुवंशस्य तदनन्तर श्लोकं कोविदपुस्तके 30तमश्लोकमस्ति तदनन्तरम् इतः पूर्वं किं दृष्टवन्तः नन्दिनी एकां गुहां प्रविशति तत्र गुहायाः विवरणमपि अस्ति तदनन्तरं किं भवति दिलीपः नन्दिन्याः पृष्ठभागे चलति परन्तु तत्र पर्वतस्य सौन्दर्यं पश्यति तत् दृष्ट्वा सः मग्नः भवति so he is enjoying the nature and he किं एकक्षणमेव नन्दिन्याः उपरि तस्य दृष्टिः न भवति तस्मिन् क्षणे एव एकः सिंहः आगत्य नन्दिन्याः आक्रमणं करोति तदनन्तरं किं भवति इति अस्मिन् श्लोके अस्ति रोहिणी महोदय भवती करोति वा अन्वयरचना प्रयत्नं करोति वा आं महोदय ततो मृगेन्द्रगामी बदाय पद्यस्य शरं शरण्यः जातापि शङ्को नृपतिर्निषङ्गात् उद्धृतम् ऐच्छत् प्रसभोद्धृतारिः दीर्घं पदमस्ति परन्तु सुलभमेव एकवारं पुनः अन्तिमं पदं पठतु कृपया नृपतिर्निषङ्गात् उद्धृतमैच्छत् प्रसभोद्धृतारिः उत्तमम् नृपतिर्निषङ्गात् उद्धृतमैच्छत् प्रसभोद्धृतारिः सर्वं पठतु ततो मृगेन्द्रगामी बदाय बद्यस्य शरं शरण्यः जातापि शङ्गो नृपतिर्निषङ्गात् उद्धृतमैच्छत् प्रसभोद्धृतारिः उत्तमं ततो मृगेन्द्रगामी वधाय वध्यस्य शरं शरण्यः जाताभिषङ्गो नृपतिर्निषङ्गात् उद्धृतमैच्छत् प्रसभोद्धृतारिः श्लोकः तु सुलभमेव सामान्य अर्थं किं तदनन्तरम् इत्युक्ते यदा दिलीपः दृष्टवान् नन्दिन्याः कोऽपि सिंहः आक्रमणं करोति इति सः तत् दृष्ट्वा सिंहं हन्तुं तूणीरात् बाणम् उद्धर्तुम् इष्टवान् अवगतम् महोदय
वदतु महोदय। तत्रापि मृगेन्द्रस्य मृगेन्द्रगामी वधाय वध्यस्य. See, the shabdas are so शरं beautifully said. शरण्यः। Charam Sharanyah. See, उत्तमम्। एतत् सर्वं कालिदासस्य महत्यमस्ति किल। हम्म। आ, अस्तु। आम्, गृहकार्ये गृहकार्ये मया एकं श्लोकं दत्तं। कोऽपि कृतवान् वा, कृतवती वा रघुवंशात्? न वा? सुन्दरं श्लोकमस्ति। किमस्ति महोदय राजश्री? अग्रिमसप्ताहे करोमि महोदय। अस्तु। सः श्लोकः अपि बहु सुन्दरः अस्ति। दिलीपः यदा वनं गच्छति तदा किं किं भवति। indirectly talks about the greatness of Dilipa, not directly. कुर्वन्तु तदनन्तरं तस्य विषये सम्भाषणं कुर्मः। पदविच्छेदं करोतु महोदय। ततः मृगेन्द्रस्य मृगेन्द्रगामी वधाय वध्यस्य शरं शरण्यः जात अभिषङ्गः जातः अभिषङ्गः अभिषङ्गः यदि जातः अस्ति चेत् जाताभिषङ्गः इति भवति वा? जात अभिषङ्गः नृपतिः निषङ्गात् निषङ्गः इत्युक्ते निषङ्ग अपमानं न तूणीरं। निषङ्ग इत्युक्ते तूणीरम् इत्युक्ते क्विवर् यत्र बाणानि सन्ति। उद्धृतम् ऐच्छत् प्रसवोत्तृदारी एकमेव पदमस्ति। ततः मृगेन्द्रस्य मृगेन्द्रगामी वध्यस्य शरं शरण्यः जात अभिषङ्गः नृपतिः निषङ्गात् उद्धृतम् ऐच्छत् प्रसभ उद्धृत अरिः। अत्र केवलं मम चिन्तने अन्तिमपदमेव किञ्चित् कठिनमस्ति। सर्वाणि पदानि सुलभानि एव अहं चिन्तयामि। सत्यमेव किल महोदय? उद्धर्तुम् अथवा उद्धृतम्? उद्धर्तुम् ऐच्छत्। उद्धर्तुं निषङ्गात् उद्धर्तुं। सामान्यवाक्यं किम्? नृपतिः ऐच्छत् किल। अत्र क्रियापदं नृपतिः ऐच्छत्। किं कर्तुम् ऐच्छत्? वधाय निषङ्गात् शरम् उद्धर्तुम् ऐच्छत्. So that is the most basic vakya. Most basic vakya, of course, Nrupatihi Aichat. Nrupatihi
वधाय निषङ्गात् शरम् उद्धर्तुम् ऐच्छत्. So that is the most basic artha of this shloka. Everything else is either a vivaranam of Dilipa or adds kada ityadi. Pashyamah. सन्धि कार्यं करोतु. ततः मृगेन्द्रस्य ततो तदा भवति विसर्ग सन्धि उत्तम गुणम् उत्तमं गुणं मृगेन्द्रस्य मृगेन्द्रस्य गुणसन्धि हाँ, मृगेन्द्रगामी गुणसन्धि अत्र शरं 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 शरण्य it is anuswara sandhi anuswara and jatabhishangat chavarna dirgha sandhi नृपतिः विसर्गसन्धि विसर्ग न अत्रापि सन्धिः अस्ति किल जाताभिषङ्गो विसर्ग विसर्गस्य उत्तम गुणं नृपतिः विसर्ग रेपः नृपतिः जष्टं निषङ्गात् जष्टम् उत्तमम् उद्धृतं उद्धृतं प्रसव उद्धृत अरि उद्धृतारिः तर्हि सवर्णदीर्घसन्ध्या अत्र प्रसवोत्र गुणम् उत्तमं तावदेव. ततः मृगेन्द्रस्य ततो मृगेन्द्रस्य विसर्गस्य उत्तमं गुणं मृग इन्द्रस्य मृग इन्द्रगामी मृगेन्द्रगामी गुण शरं शरण्यः अत्र अनुस्वारः जात अभिषङ्गः जाताभिषङ्गः सवर्णदीर्घ जाताभिषङ्गः नृपतिः जाताभिषङ्गो नृपतिः पुनः विसर्गस्य उत्तमं गुणं नृपतिः निषङ्गात् नृपतिर्निषङ्गात् विसर्गस्य रेफः निषङ्गात् उद्धर्तुं जष्ट्वम् मया अन्तिमस्य न लिखितं प्रायः न लिखितं प्रसभा उद्धृता प्रसभोद्धृता गुण उद्धृतारिः सवर्णदीर्घसन्धिः उत्तमम्. ततः पदस्य विवरणं किम्? दकारान्त पुल्लिङ्ग तत् शब्द प्रथम विभक्ति एकवचनम्. एवं वा? तत्शब्दस्य प्रथमविभक्ति एकवचनं ततः वा? नो पुल्लिङ्गे किं भवति? तत्शब्दस्य प्रथम एकवचनं सः नपुंसकलिङ्गे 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 तद् ततः नास्ति किल. स्त्रीलिङ्गे तु सा अस्ति. So it's not a tat shabda. ततः that is अव्ययम्. अतः यतः ततः सर्वम् अव्ययम्. अव्ययम्. अर्थः कः? अधः because of that. संस्कृते किं भवति? अनन्तरं पर्यायपदानि कानि? स्मात्
तस्मात् अनन्तरं अन्य कोऽपि वक्तुम् इच्छति वा? पर्यायपदानि बहूनि सन्ति किल? तस्मात् परं परं तस्मात् परम् अपरं तदनन्तरं पश्चात् तत्पश्चात् अपरं परस्तात् उत्तरतः बहूनि सन्ति। अस्तु, मृगेन्द्रस्य अकारान्त पुल्लिङ्गे मृगेन्द्र शब्दः पञ्चमी विभक्ति एकवचनं। पुनः का विभक्तिः? षष्टि महोदय। षष्टि षष्टि एकवचनं। विभक्ति एकवचनं। मृगेन्द्रगामी अर्थः कः? मृगेन्द्रः इति सिंहः। अस्मिन् सन्दर्भे सिंहः, सिंहस्य सिंहस्य मृगेन्द्रगामी मृगेन्द्रगामी एकपदम् एव महोदय। एकमेव पदं, समस्तपदमस्ति। अहमेकं क्लू ददामि। स्त्रियः विवरणमस्ति, गजगामिनी इत्यस्ति किल? गजगामिनी इत्युक्ते किम्? गजमिव गन्तुं तस्याः गमनं गजस्य गमनमिव अस्ति। गजगामिनी स्त्रीलिङ्गं गामिनी अस्ति, पुल्लिङ्गे गामी अस्ति। इदानीं वदतु, मृगेन्द्रगामी। मृगेन्द्रगामी it is मृगेन्द्रगामिन् शब्दः महोदय। गामिन् शब्दः सत्यं। मृगेन्द्रगामिन् शब्दः प्रथमा विभक्ति एकवचनम्। अर्थः कः? मृगेन्द्रमिव गमनं। मृगेन्द्रमिव गमनं वा? मृगेन्द्रगमनमिव गमनं वा? मृगेन्द्रगमनम् इव गमनं। अत्र नकारान्त, क्षम्यताम्, नकारान्त। गामिन्, मृगेन्द्रगामिन् पदमस्ति। प्रथमा एकवचनं। यस्य गमनं मृगेन्द्रस्य गमनमिव अस्ति। यथा सिंहस्य गमनमस्ति, तस्यापि एवमेव गमनमस्ति। नो चेत् सिंहगमनः इत्यपि वक्तुम्। अर्थः कः? किं वक्तुम् इच्छति अत्र? नृपः एव। सिंहगमनः इत्युक्ते किम्? सिंहमिव गमनं। सिंहमिव गमनं, सिंहगमनमिव गमनं। परन्तु why is he using that? What's he trying to convey? सिंहस्य गमनं कीदृशं भवति? कोऽपि प्रयत्नं कर्तुम् इच्छति वा? गाम्भीर्यमस्ति। तदनन्तरं like a royal सत्यम्। अनन्तरं किम् अस्ति? सिंहं
steadfast स्टेड्फास्ट् फियर्लेस् फियर्लेस् अपि अस्ति परन्तु अत्र प्रसङ्गं पश्यन्तु उद्धर्तुं वध्यस्य उद्धर्तुं बाणम् उद्धर्तुं वध्यस्य वधाय बाणम् उद्धर्तुम् ऐच्छत् कस्यापि वधां कर्तुम् इच्छति सो यदा सिंहः वधां कर्तुम् इच्छति तस्मिन् समये तस्य गमनं कीदृशं भवति आक्रोशं झटिति करोति किल अस्तु अस्तु he springs at the prey very very quickly in one instant the zebra or deer or whatever is gone so atra prasangam drishtva गमनं सिंहगमनम् इव अस्ति कीदृशं गमनम् इति वदामः so in some other circumstance royal gamanam इत्यादि उचितं भवति परन्तु अत्र वधां कर्तुम् इच्छति दिलीपः सिंहस्य वधां कर्तुम् इच्छति अतः तस्य गमनं झटिति अस्ति he is very quick he wants to save the cow धेनुं रक्षितुम् इच्छति धेन्वाः रक्षणं कर्तुम् इच्छति अत्र मृगेन्द्रगामिन् इति पदस्य किञ्चित् अधिकं विवरणमस्ति मृगेन्द्रगम् निनिः इति एकः प्रत्ययः अस्ति तस्य योजनेन इन् इति अन्ते आगच्छति मृगेन्द्रगम् मृगेन्द्रगामिन् आकारं किमर्थमस्ति तत्तु सूत्रं दृष्ट्वा एव वक्तुं शक्नुमः परन्तु निनि इत्यस्य योजनेन पदस्य अन्ते इन् इति श्रूयते अतः मृगेन्द्रगम् प्लस निनि बिकम्स मृगेन्द्रगामिन् गामिन् इति प्रातिपदिकम् अस्ति अतः मृगेन्द्रगामी मृगेन्द्रगामिनौ मृगेन्द्रगामिनः इति प्रथमा विभक्ति रूपाणि सन्ति स्वामी स्वामिनौ स्वामिनः स्वामिन् इति प्रातिपदिकं स्वामी स्वामिनौ स्वामिनः एवमेव मृगेन्द्रगामी मृगेन्द्रगामिनौ मृगेन्द्रगामिनः इति निनिः इति प्रत्ययः अस्ति महोदय इस् तद्दिदान्तं निनिः अस्मिन् स्तरे पठिष्यामः तद्दिदान्तं न जानामि एतत् नास्ति परन्तु मया अत्र अन्तिमे किञ्चित् समाचारं अन्ते पश्यामः अस्तु बधाय आकारान्त पुल्लिङ्गे बध शब्द क्षम्यताम् ऐ म्यूटेड् यू बै मिस्टेक् अन्म्यूट् करोतु महोदय क्षम्यताम् वधाय अकारान्त पुल्लिङ्ग बध शब्दः चतुर्थी विभक्ति एकवचनं वधाय अर्थः हन्तुं हनाय हननं कर्तुं संहराय वधां कर्तुं हननाय वध्यस्य महोदय तत्र
is it Subandam I mean, it's a Subandam, all right, but is it like a Vadhidatuhu Tatra Lyab Pratyaya or no? Or it is just Samharaya? चतुर्थी विभक्ति एव वधा इति Okay. पदस्य चतुर्थी Okay. पद्यस्य पद्यस्य वद्य शब्द अकारांत पुल्लिंग वद्य शब्दः षष्ठी विभक्ति एकवचनम् अर्थः वदं वदं कर्तुम् अर्हति वधां कर्तुं यः अर्हति यस्य अर्हतिः अस्ति he who needs to be killed उत्तमम् हननार्हस्य हन्यस्य वधार्हस्य शरम् अत्र क्षम्यतां वध्यस्य कस्य विषये अस्ति अत्र हू इस् इट् रेफरिङ्ग् सिंहः सिंहः मृगेन्द्रगामी हू इस् इट् रेफरिङ्ग् टु मृगेन्द्रगामी दिलीपः सत्यं दिलीपः शरम् शरम् अकारान्त that is नपुंसकलिंग or पुल्लिंग द्वितीय विभक्ति एकवचनम् शर शब्दस्य शर शब्द द्वितीय विभक्ति एकवचनम् अर्थः कः अर्थः बाणं तदनन्तरं शरण्यः शब्द शरण शब्द नो शरण्य शब्द शरण्य अकारान्त पुल्लिंगे शरण्य शब्द प्रथम विभक्ति एकवचनम् अर्थः शरण्यः शरणं कर्तुम् अर्हतः यः शरणं ददाति he who protects यः शरणं ददाति सः शरण्यः अस्मिन् सन्दर्भे कः शरण्यः दिलीपः अत्र एकं विषयं पश्यतु शरम् इति अपि श्रु धातोः उत्पन्नः भवति शरण्यः अपि श्रु धातोः एव उत्पन्नः भवति अत्र अन्या यत् योजनेन शरण्य भवति परन्तु both of them from shru which means to destroy नाशनं बाणं नाशनं करोति अतः शरं परन्तु अत्र यः रक्षां करोति सः शरण्यः even though it comes from shru रक्षा शरण्यः that looks like the प्रत्यांतम् यत् अस्ति शरात् रक्षति इति एवं वा न जानामि प्रायः अग्रे जाताभिषङ्गः अभिषङ्गः इत्युक्ते जानाति वा कोऽपि जात अपमानम् जाताभिषङ्गः अपमानम् उत्तमं पदस्य विवरणं किम्
संग अभिसंगः समस्तपदमस्ति जाताभिषङ्ग सो जातः अभिसंगः न न न जाताभिषङ्गः एकमेव पदम् जाताभिसंगः जाताभिसंगः is that is samatha, समासमेव so that is बहुव्रीहि भवति बहुव्रीहि आमां जा कीदृशं पदमस्ति अकारान्तं वा किं प्रथमं अकारान्तपदं जात अभिसंगशब्दस्य पुल्लिङ्ग प्रथमविभक्ति एकवचनम् अर्थः कः अपमानं जात इत्युक्ते किम् अपमानं प्राप्नुतः यस्य अपमानम् अभवत् अत्र कस्य विषये अस्ति कः दिलीपः एव किमर्थम् अपमानं तस्य भवति कथं भवति सिंहं धेनुम् आक्रमणं करोति धेनोः आक्रमणं करोति सः शरण्यः रक्षकः अस्ति तदापि सिंहः आगत्य धेनोः आक्रमणं करोति तत् एव तस्य पराजयः अपमानं भवति he is supposed to be a रक्षकः तदापि सः तस्याः रक्षणं न कर्तुम् अशक्तः रक्षणे अशक्तः अतः जाताभिषङ्गः पराजयः तस्य पराजयमेव किल so he is supposed to protect but because of a momentary lapse the lion attacked Nandini अतः सः पराजयः यस्य पराभवम् अभवत् सः नृपतिः इकारांत पुल्लिंग और नृपति शब्दी प्रथमा विभक्ति एकवचनम् अत्र नृपतिः कः नृपतिः राजा दिलीपः अनन्तरं निषङ्गात् निषङ्ग शब्दः अकारान्त पुल्लिंग निषङ्ग शब्दः पंचमी विभक्ति एकवचनम् अर्थः कः निषङ्गात् तूणीरात् उत्तमम् उद्धर्तुम् that is तुमुन् शब्दान्त तुमुनान्तपदं सत्यम् उत् इति आगच्छति किल उत् धर्तुम् उद्धर्तुम् तूणीरात् निषङ्गात् शरम् उद्धर्तुम् ऐच्छत् इदानीं वदतु उद्धर्तुम् इत्युक्ते किम् तूणीरात् उद्धर्तुम् ऐच्छत्
उद्धर्तुं सिंहम् उद्धर्तुं न न न न न न निशङ्गात् बाणम् उद्धर्तुम् ऐच्छत् try to take the bottom out of it. सत्यं संस्कृते किं भवति संगात् स्वीकर्तुं स्वीकर्तुम् ऐच्छत् ऐच्छत् it is लङ् लकार इष् धातु प्रथम विभक्ति एकवचन परस्मै आत्मने आत्म परस्मैपदी अर्थः कः ऐच्छत् इष्टवान् इष्टवान् अत्र नृपतिः अस्ति अतः इष्टवान् सत्यम् अवाञ्छत् एतदपि वक्तुं शक्नुमः अन्तिमं पदम् अत्र पदत्रयमस्ति प्रसभ उद्धृत अरिः अरिः इत्युक्ते enemy शत्रु शत्रु प्रसभ अरेः अरयः उद्धृतम् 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 just हननं कर्तुं हननम् अस्ति अटैक एवं स्वीकुर्मः हननम् एवं स्वीकुर्मः प्रसभ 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 is out of anger न कोपं नास्ति जानाति वा प्रसभ इत्युक्ते किम् इति कोऽपि अन्य कोऽपि जानाति वा अस्माभिः एतत्तु नूतनं पदमेव प्रसभ इत्युक्ते बलं सः प्रसभ बलेन अरयः उद्धृतं करोति यः बलेन शत्रूणाम् उद्धृतं करोति अस्य विषये अस्ति एतत् विवरणम् अरिः सिंहविषये न न न न समस्तपदं पश्यतु बलात् शत्रूणाम् उद्धृतं कोऽपि कृतवान् सः प्रसभोद्धृतः दिलीपः महोदय एकः प्रश्नः उद्धर्त इति पदस्य अर्थः टु लिफ्ट् स्वीकर्तुं तत्र अर्थः इस् वदतु तत्र प्रसंगे मीन्स् हननं परन्तु द प्रीवियस् उद्धर्तुम् ऐच्छत् तत्र इट् इस् टु स्वीकर्तुम् आर् टु लिफ्ट् सो हियर् पदं भिन्नमस्ति उद्धर्तुम् उद्धृत
भिन्नभिन्नपदमस्ति। उद्धृत ओके उद्धृत ओके उद्धृतः आवर्हितः उन्मूलितः एतत् सम्यक् अस्ति। उन्मूलितः टु रिमूव् ओके ओके or to remove okay सो प्रसभ बलात् बलम् उपयुज्य अस्य कस्यापि उन्मूलनं करोति सः उन्मूलनं करोति अरिः कस्य उन्मूलनं करोति शत्रवः सो he who removed an enemy by force इति प्रसभोद्धृतारिः इत्यस्य अर्थः येन बलात् शत्रुः उन्मूलितः येन बलात् शत्रोः उन्मूलनम् अभवत् इत्यर्थः he by whom the shatru got removed by force. So what is it showing? What quality is it showing about this person? Iram. Dauryam. Shaurya, balam. So there are couple of conflicting vivaranani, visheshani for Dilipa. Prathamam tu Nrupatihi asti. Nrupatihi asti ityanena saha Sharanyaha. Kila. So he is a king, so he is a protector because of that. Parantu saha जाताभिषङ्गः पराजयः किमर्थं पराजयः नन्दिन्याः रक्षणं तस्मिन् क्षणे न कर्तुं शक्तवान् अतः सः जाताभिषङ्गः सः केवलं जाताभिषङ्गः वा न सः तस्य बलमस्ति कथं जानीमः सः प्रसभोद्धृतारिः बलात् शत्रोः उन्मूलनं कर्तुं शक्तवान् सः सो ही defeated or he removed enemies by the force of his strength. So this is showing he is also a very strong person. So he's not just a defeated person, but he's also a very strong person. तदनन्तरम् एकम् अन्यं विशेषणमपि अस्ति मृगेन्द्रगामी सः झटिति निर्णयं कर्तुं शक्नोति कस्मिन् विषये नन्दिन्याः रक्षणविषये सः झटिति निर्णयं कर्तुं शक्नोति अतः मृगेन्द्रगामी अस्ति इत्यनेन सः शरं निशङ्गात् उद्धर्तुम् ऐच्छत् so he assessed the situation and he immediately went to take the bana out of the nishanga. भवान् भाष्यकारः एव महोदय कालिदासः सत्यं भवान् भाष्यकारः अहं वा कालिदास न एवं न अस्तु सर्वेभ्यः अवगतं वा Mahodaya, can you Prasabha Uddhrita Harihi तस्य अर्थम् एकवारं पुनः वा अरिः इत्युक्ते शत्रुः किल आं महोदय उद्धृत इत्युक्ते उन्मूलितः इत्युक्ते किम् उत्पाटितः कोऽपि कुत्रापि तिष्ठति सः तस्य तस्मात् उन्मूलनं करोति so the enemy is in some place this person is prasabha with force is capable of removing the shatru from that place prasabha balat unmulita arihi yena saha he by whom the enemy can be removed or is removed by force ityartha
अस्तु इदानीम् अवगतं वा? आं महोदय कुत्र Udhrita is removing them. हा? Udhrita is removing. आम्, रिमूविङ्ग्, सत्यम्। उन्मूलनम् इत्युक्ते रिमूविङ्ग् ओन्लि, रैट्? निवारणं। हा। कुत्र क्लेशः अस्ति राजश्री महोदय? न महोदय हम्म। अवगतं। प्रशान्त् महोदय अवगतं? मया चिन्तितवती उद्धृतम् इत्युक्ते सम्थिङ्ग् विच् इस् कमिङ्ग् अप्। सत्यं सत्यं तदपि उद्धृतजलम् इत्युक्ते वाटर् स्प्रिङ्ग्। सत्यं तदपि अर्थम् अस्ति। So even there it comes out by force, किल? भूमेः उद्धरणं कर्तुं जलं बहिः आगच्छति। सत्यम्। अत्र अस्मिन् सन्दर्भे एकः अन्यः अपि अर्थः अस्ति। ही रिमूव्ड् इत्यर्थः। इदानीम् अवगतम् राजश्री महोदय? आं महोदय। प्रशान्त् महोदय अवगतम्? महोदय। अस्तु। समासानां विग्रहवाक्यं वदतु। मृगेन्द्रस्य। रोहिणी महोदय, मृगेन्द्रस्य। मृगाणाम् इन्द्रस्य षष्ठी तत्पुरुष। न मृगाणां किम्? मृगाणाम् इन्द्रस्य। इन्द्रस्य वा? कथं? मृगेन्द्रस्य। न यदि वयं विग्रहं कुर्मः इन्द्रः, मृगाणाम् इन्द्र, प्रथमा विभक्तिरूपम् आगच्छेयुः। मृगाणाम् इन्द्रः, तदनन्तरं किम् वक्तव्यम्? तस्य। कः समासः? षष्ठी तत्पुरुष। उत्तमम्। महोदय, मृगेषु इन्द्रः न वा? अमंग मृगेषु सप्तमी तत्पुरुषे नियमः अस्ति किल? इन्द्रः इति उत्तमः इति अर्थः सत्यं प्रायः वक्तुं शक्नुमः। परन्तु भानुमहोदय अत्र सप्तमी अस्ति मृगे, that would be the key among the mrig, not there, which is in the Shashti, I think. पुनः मृगों का राजा, मृगों में राजा, तो then it would be someone in the mrig. This is what I think. मृगेषु इन्द्रः सप्तमी अस्ति चेत् मृगो में, that will be सप्तमी, right? आम् महोदय। परन्तु अत्र मृगों का राजा, मृगों में राजा मृग होगा, मृगों का राजा नियमाः नियमं तु अनुसरति एव। इन्द्रः इति उत्तमः इति वक्तुं शक्नुमः। अतः नियमानुसारं सप्तमी अपि भवेत्, परन्तु अर्थरीत्या प्रायः षष्ठी एव साधुः। अग्रे मृगेन्द्रगामी। देवताओं का राजा, देवताओं में राजा, देवताओं का राजा इंद्र है। लेकिन हिंदी इट इज मोस्टली सत्यम सत्यम। मृगेन्द्रगामी, मृगेन्द्रम
मृगेन्द्रः पुनः इव मृगाणाम् इन्द्रः मृगेन्द्रः मृगम् तावदेव तावदेव अत्र गामी इति निनि प्रत्ययः अस्ति अत्र समासः नास्ति केवलं मृगेन्द्रः मृगाणाम् इन्द्रः मृगेन्द्र प्लस गम प्लस निनि will give you मृगेन्द्र गामी but samasa is only this. मृगेन्द्रस्य गमनम् इव तदपि मया चिन्तितं मृगेन्द्रस्य गमनमिव यस्य गमनं मृगेन्द्र परन्तु समस्तपदे मृगेन्द्रगामी आगच्छति वा इति अहं न जानामि अर्थरीत्या तु सत्यं मृगेन्द्रगमनमिव गमनं यस्य सः उपमान पूर्वपद इट् विल् बि बहुव्रीहि तत्र उपमानपूर्वपद बहुव्रीहि सत्यं परन्तु परन्तु तथा करणेन एवं समस्तपदं भविष्यति वा इति अहं न जानामि गामी इति पदं गामी will it come or not that I don't know but we know that gami comes because of the nini pratyaya whether it will come when we do that particular bahuvrihi also I am not sure. जाताभिषङ्गः पुस्तके पुस्तके एवमेव अस्ति जाताभिषङ्गः that is बहुव्रीहि जातः अभिषङ्गः यस्य सः कीदृशः बहुव्रीहिः षष्ट्यन्तम् अनन्तरं बहुव्रीहौ वयं प्रभेदाः दृष्टवन्तः किल षष्ट्यन्त सामान्य समानाधिकरण बहुव्रीहि जातः अभिषङ्गः यस्य सः यस्य अपमानं अभवत् इत्यर्थः राजश्री महोदय अवगतं वा एषः आं महोदय प्रशान्त महोदय अवगतम् this jatah what this one is not well born इति स्वीकरोतु निकला हुआ जिसका अपमान हुआ अंतिमं प्रसवोद्धृतारिः अत्र त्रीणि पदानि सन्ति अतः समासद्वयं भवेत् प्रसव उद्धृतः बलात् उन्मूलिता शत्रु so that is तृतीय तत्पुरुषः प्रसवेन उद्धृतः प्रसभेन उद्धृतः प्रसवोद्धृतः उत्तमं तृतीया तत्पुरुषः प्रसव उद्धृतः हरिः that will be बहुव्रीहि प्रसव उद्धृतः विग्रहवाक्यं कथं so prasabodhruta removed by forcible removal and shatru how will you join them you already said it's a bahuvrihi and it refers to Dilipa बहु प्रसवोद्धृतः हरिः
प्रसभोत्तरस्य हरिः If it is prasabodhrutasya arihi, then it is not bahuvrihi. Correct? आम् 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 प्रसभोत्तर आङ्ग्लभाषायां वदामि, he by whom the enemy was removed by force. प्रसभोत्तरेण Ah, हरिः prasabodhrutena. हरिः. So that is तृतीय न न न न प्रसबोधृतेन हरिः कथं बहुव्रीहि समासः भवति? आम् that will be तत्पुरुषः. अत्र अन्यपदस्य पदार्थस्य विवरणमस्ति. हरिः इट्स् हरि शत्रु. इट्स् नाट् अबौट बिलीफ डायरेक्टली. इट्स् नाट टॉकिंग अबाउट हरि. इट्स् टॉकिंग अबाउट बिलीफ. राजश्री महोदय प्रयत्नं इच्छति वा? प्रसभोत्तरः हरिः वदतु वदतु यस्य सः पुनः पुनः प्रसभोत्तरः हरिः यः सः by whom? He by whom? येन सह येन सह येन सह प्रसबोद्धृताः भवती एकवचने उक्तवती, परन्तु चिन्ता नास्ति. बहुवचने प्रसबोद्धृताः अरयः येन he by whom enemies were removed by force इत्यर्थः. तृतीयार्थ समानाधिकरण बहुव्रीहिः. सर्वेभ्यः अवगतं वा? आं महोदय. राजश्री महोदय. आं महोदय. प्रशांत महोदय. अस्तु, प्रश्नान् पृच्छतु रोहिणी महोदय. कः ऐच्छत् नृपतिः ऐच्छत् कीदृशः नृपतिः मृगेन्द्रगामी पुनः कीदृशः शरण्यः पुनः कीदृशः जाताभिषङ्गः पुनः कीदृशः प्रसभोत्तरः हरि. रुक्मिणी महोदय म्यूट मध्ये भवतु कृपया. किम् ऐच्छत् शरम् शरम् ऐच्छत् शरम् ऐच्छत् नो किं कर्तुम् ऐच्छत्? कर्तुम् अत्र तुमनान्तरं किं कर्तुम् ऐच्छत् उद्धर्तुम् ऐच्छत् किम् उद्धर्तुं शरम् उद्धर्तुं कम् उद्धर्तुं द्वितीया विभक्ति किल? आम् कम् उद्धर्तुं शरम् उद्धर्तुं कस्मात् उद्धर्तुं निसङ्गात् उद्धर्तुं किमर्थं उद्धर्तुं वदाय उद्धर्तुं कस्य उद्धर्तुं
कस्य उद्धर्तुं न नो नो कस्य कस्य वधाय हा, मृगेन्द्रस्य वधाय हा, ततः अवशिष्यते। ततः हा, तदनन्तरम् अनन्तरम् इति अर्थः। नन्दिनी गुहां प्रविश्य अनन्तरं हा, सत्यं। प्रश्नः किं भवति तत्र? mm, mm, कस्य उत्तरं ततः भवति? कदा? कदा हा, कदा ओके कदा? when he tried to take the बाणं, तदा, ततः। अस्तु, कः ऐच्छत्? नृपतिः। तदनन्तरम् एतानि सर्वाणि तस्य विवरणानि सन्ति, विशेषणानि सन्ति। किं कर्तुम् ऐच्छत्? उद्धर्तुम् ऐच्छत्। किम् उद्धर्तुं? शरम् उद्धर्तुं, शरं स्वीकर्तुं। कस्मात् शरं स्वीकर्तुम् इच्छति? निषङ्गात्। हा। किमर्थम् उद्धर्तुं, शरम् उद्धर्तुम् ऐच्छत्? वधाय। कस्य वधाय? मृगेन्द्रस्य। कीदृशस्य मृगेन्द्रस्य? वध्यस्य। एतत् वयं न कृतवन्तः। अत्रापि मया न लिखितम्, अहं लेखिष्यामि। वध्यस्य। कदा ऐच्छत्? तस्य। तावदेव। अन्वयं करोतु। ततः हम्म, नृपतिः हम्म, मृगेन्द्रगामी शरण्यः हम्म, जाताभिषङ्गः प्रसभोत्रधारी हम्म, प्रसभोत्रधारिः हम्म, मृगेन्द्र मृगेन्द्रस्य वधाय निषङ्गात् शरम् हम्म। उद्धर्तुम् ऐच्छत् वध्यस्य मृगेन्द्रस्य वधाय। सत्यम्। एवम् अस्ति। अ, साधारणतया विशेषणानि पूर्वम् आगच्छति, विशेष्यम् अन्तिमे आगच्छति। सो इन्स्टेड् आफ् नृपतिः मृगेन्द्रगामी इत्यादि, मृगेन्द्रगामी जाताभिषङ्गः प्रसवोद्धृतारिः शरण्यः नृपतिः। एवं साधारणतया एवं लिख्यते। प्रथमं विशेषणानि भवन्ति, अनन्तरं विशेष्यं भवति। अत्रापि मृगेन्द्रस्य इति विशेष्यम् अस्ति, तस्य विशेषणं यस्य अस्ति। हा। अर्थरीत्या एवमपि लेखितुं शक्यते। यथा भवती उक्तवती तथापि लेखितुं शक्यते, परन्तु एवं लेखनेन अर्थं सुलभं भवति अवगमने। ततः मृगेन्द्रगामी जाताभिषङ्गः प्रसवोद्धृतारिः शरण्यः नृपतिः वध्यस्य मृगेन्द्रस्य वधाय निषङ्गात् शरम् उद्धर्तुम् ऐच्छत्। अवगतम्? सर्वेभ्यः अवगतं वा? आं महोदय। आं महोदय। तात्पर्ये प्रत्येकस्य पदस्य पर्यायं योजयतु।
तात्पर्यम् आगच्छति। एकम् अन्तिमं विषयं वक्तुम् इच्छामि। निनिः इति दृष्टवन्तः। यत्र युक्त इति भावम् अर्थम् अहं वक्तुम् इच्छामः, तत्र निनिः इति प्रत्ययः आगच्छति। उदाहरणार्थं कोऽपि व्यक्तिः अस्ति, सः ज्ञानयुक्तः अस्ति, ज्ञानी अस्ति, नो चेत् अधिकारयुक्तः अस्ति, सः अधिकारी अस्ति, उद्योगयुक्तः अस्ति, उद्योगी अस्ति। किं भवति? ज्ञान इत्यस्य निनिः इत्यनेन योजनेन इन् इति श्रूयते। Jnana in becomes jnanin. So the pratipadikam will be jnanin. Yatha swamin nityasya swami swaminau swaminaha jnani jnaninau jnaninaha. I will fix it. Evam vada ninihi vadin iti bhavati. Vadi vadinau vadinaha. नपुंसकलिंगं पदं, क्षम्यतां। ज्ञानी ज्ञानिनी ज्ञानीनि, no, something is wrong here. I will fix it. अधिकारी अधिकारा निनि इत्यनेन अधिकारिन् इति प्रातिपदिकं भवति। अधिकारी किं भवति अत्र? I need to fix the Prathama Vibhakti Rupa. Parantu, where we want to say Yukta, there Nini is used. Astu. Samapayamaha maya karyartham gantavyam. Rukmini Mahode Mangalashlokam Karotu Samapayamaha. पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादाः। धन्यवादः महोदय। अस्तु। धन्यवादः।